ीमरूपी महारुद्रा वज्रहनुमान मारुती वनारी अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूत वैष्णव गायका दीनानाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुरे कालाग्नि देखता कापति भये ब्रह्माण्डे मालिली नेणो आवळे दन्तपङ्कती ज्वाळा ज्वाला ताटिल्या वळे उच्छने मुरडिले माथा किरिटी कुंडले भरी सुवर्ण कटीका सोटी घंटा किंकिनी ठकारे पर्वता ऐसा नेतका सडपातउ चपलांग पाहता मोठे महाविद्युल्लते परि कोटि कोटि उड्डाणे जे पावे उत्तरे कडे मन्दा सारिखा द्रोणु क्रोधे उत्पाटिला बले अगुति नेला आला गेला मनोगति मनासे टाकिले मागे गति अनुपासोनि ब्रह्माण्डा एव तया सी तुळणा कोठे मेरु मन्दारधाकुटे ब्रह्माण्डा भोगते वेढे वज्रपुच्छे कुरु तया से पूरणा कैशि ब्रह्माण्डि पाहता न से आरक्तदे सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य धान्य पशुवृद्धि पुत्रपौत्र समस्त हि रूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेत सम्बन्धादि रोगव्याधि समस्त हि नासति ूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले बले दृढदेवो निस्सन्देवो गुणे रामदासे अग्रगर्णु कपिकुलासिमण्डणू रामरूपी अन्तरात्मा दर्शने दोष भीमरूपी महारुद्रा वज्रहनुमानमारुती नारे अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठवि बले सौख्यकारे शोकहर्ता दूतवैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे ऊचलि बाहो आवेशे लोटला पुडे कालाग्नि देखता कापति भये ब्रह्माण्डे मायिली नेणु आवळे दन्तपङ्कति ज्वाळा ज्वाला ताटिल्या तातिल्यावळे उच्छले मुरडिले माथा किरिटी कुण्डले वरी सुवर्ण कटिका सोटी घंडा किंकिनिलांगला ठकारे पर्वता ऐसानेटका सरपा तळू चबलांग पाहता मोठे महावित गुल्लते पदी कोटिचा कोटि उड्डाणे जे पावे उत्तरे कडे मन्तात्री सारिखा द्रोणू क्रोधे उत्पाटिला बळे गेला म मनासी टाखिले मागे शी तुरणा नसे आनुपासोनी ब्रह्मांडा एवढ़ा होत जात असे तयासी तुरणा बोथे मेरु मंदार धाकुटे ब्रह्मांडा भोवते वेढे वज्रपुच्छे पुछे करूशके तयासी तुरणा कैचि ब्रह्मांडी पाहता नसे आरक्त द वाडता बाढकावाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समस्तै पावति रूप विद्यादिस्तोत्रपाठे करोण्या भूतप्रेत सम्बन्धादिरोगव्याधि समस्तै नासति दूटति चिन्ता आनन्दे दर्शने हे धरा पन्धरा श्लोके लाभे शोभने भले दृढदेवो निस्सन्देवो चन्द्रकला गुणे रामदासी अग्रवर्णु मण्डणु रामरूपी अन्तरात्मा दर्शने दोषना भीमरूपी महारुद्रा वज्रहनुमान मारुति वनारे अञ्जनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला ऊथवि बले सौख्यकाली शोकहर्ता धूत दिनानाथा दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे ऊचली बाहो आवेशे लोटला पुरे काळाग्नी काड रुद्राग्नी देखता कापती भये ब्रह्मांडे माईनी नेणू आवळे दंतपंक्ती नेत्राग्नी चालिल्या ज्वाळा भृकुटी ताजिना बळे उच्चते मुरडीले माथा किरपी कुंडले वरी सुवर्णकटिका सोटी घंटा किंकिणी लांगला ठकारे पर्वता ऐसा नेतका सडपातळू पाहता मोठे महाविद्युल्लते परि कोटि चा कोटि उड्डाणे झे पावे उत्तरे कडे मन्दात्रि सारिखा द्रोणु क्रोधे उत्पाटिला बले आनिला मागुतीनेला नेला आला गेला मनोगति मनासि टाकिले मागे गतीसी सि तुलनानसे अणुपासो नि ब्रह्माण्डा एव ढावोत तयासि पूर्णा गोधे मेरुमन्दा भोमते वेढे वज्रपुच्छे करुषके तयासि पूर्णा कैचि ब्रह्माण्डि पाहता नसे आरक्तदे ग्रासिले सूर्यमण्डला ढता बाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समस्तै पावते रूप विद्यादि स्तोत्रपाठे करोनिया भूतप्रेत सम्बन्धादि रोगव्याधि समस्त हि नासति टूटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्हरा श्लोके लाभे शोभले भले दृढदेवो निस्सन्देवो संख्याचन्द्रकला गुणे रामदासी अग्रगरुणु मण्डणु रामरूपी अन्तरात्मा दर्शने दोषना सती इति श्रीरामदासकृतसङ्कटनिरसनं मारुतिस्तोत्रं सम्पूर्णम्